अस्माकं जीवननाटके तत्तत् व्यक्तेः अनुसारं तत्तत् पात्रानुगुणं धर्माः भिन्नभिन्नाः भवन्ति। यथा पितुः धर्माः केचन भवन्ति, मातुः धर्माः केचन भवन्ति, अध्यापकस्य धर्माः, पालकस्य धर्माः, नायकस्य धर्माः, एवम् एकैकस्य व्यक्तेः तत्तत् पात्रानुगुणं धर्माः भिन्नभिन्नाः भवन्ति। यदि धर्मिणि ते धर्माः न भवन्ति चेत् धर्मिणः अस्तित्वमेव न भवति। यथा अग्निः वर्तते, अग्नेः गुणं किम्, अर्थात् अग्नेः धर्मः कः, दाहकत्वं धर्मः। यदि अग्नौ दाहकत्वं नास्ति चेत्, उष्णता नास्ति चेत् सः अग्निः भवितुमर्हति वा? तद्वदेव, यदि धर्मिणि धर्माः न भवन्ति चेत् धर्मिणः अस्तित्वमेव न भवति। अत एव विवेकिनः किं कुर्वन्ति, आनन्देन स्वकीयप्राणान्नपि त्यक्तुम् इच्छन्ति, किन्तु आत्मनः धर्मं त्यक्तुं न इच्छन्ति। तदेव प्रतिपादयति मौर्यचन्द्रोदयमहाकाव्ये, विहाय धर्मं क्वनि धर्मिणस्थितिः, विसृज्यदाहं दहनस्य का स्वता, इदं विचिन्त्यैव विवेकिनो मुदा त्यजत्यसून् किन्तु न धर्ममात्मनः इति।